నమస్కారాలు శ్రీ వేద భారతి నుండి వేద ఆశీర్వచనం ఓం శ్రీ గురుభ్యో నమీ గణానాన్ గణపతి వామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ రాజం బ్రహ్మణా బ్రహ్మణస్పతన శృణ్వన్నోతిసాదన इषेदर्जेवायवस्थोपायवस्थ देव सबता प्रापय श्रेष्ठतमाय कर्मण आप्यायध्वियागमूर्जस्वती पयस्वती प्रजापतिरनमी वयक्ष्मावस्तेन ईशतमा घसगुंसो रुद्रश्च हेति परिवो वृणक् ध्रुवा अस्ोपत सैत बहवीजमा से एता असदन् सुकृतस्य लोकेता विष्णो पाहि पाहि यज्ञम् पाहि यज्ञपतिम् पाहि माञ यज्ञनियम् श्रीपरमेश्वरानुग्रहसिद्धिरस्तु तथास्तु सकलश्रेयोऽभिवृद्धिरस्तु तथास्तु सत्याः सन्तु यजमानस्य कामाः